तन्मतं दूषयति तदसत् इत्यादिना। यदि धातोः व्यापारमात्रम् अर्थः द्वितीयायास्तु फलजनकत्वं वा अर्थः तर्हि ग्रामं गच्छति त्यजति इत्यादौ द्वितीयादितः फलसामान्यलाभेपि ग्रामं गच्छति ग्रामं त्यजति उभयत्रापि व्यापारसामान्यं धात्वर्थः द्वितीयायाः फलमर्थः इत्युक्तं। परन्तु फलसामान्यस्य द्वितीयार्थत्वेपि फलविशेषः कथं बोध्येत? ग्रामं गच्छति इत्यत्र संयोगरूपः फलविशेषः बोध्यते। ग्रामं त्यजति इत्यत्र विभागरूपः फलविशेषः अनुभूयते। एवञ्च एतादृशवाक्यश्रवणानन्तरं फलविशेषस्य संयोगविभागादेः बोधात् फलसामान्यम् इति द्वितीयार्थः तर्हि फलविशेषबोधः कथं भवितुमर्हति इति शङ्कते। फलसामान्यलाभेपि नियतसंयोगविभागाद्यलाभेन ग्रामं गच्छति इत्यत्र संयोग एव प्रतीयते, ग्रामं त्यजति इत्यत्र विभाग एव प्रतीयते इति नियमेन फलविशेषस्य बोधः न सम्भवति इति कृत्वा फलविशेषावच्छिन्नव्यापारस्यैव धात्वर्थत्वं। तथा च ग्रामं गच्छति इत्यत्र संयोगावच्छिन्नव्यापारो धात्वर्थः, ग्रामं त्यजति इत्यत्र विभागावच्छिन्नव्यापारो धात्वर्थः इत्येव वक्तव्यम्। अन्यथा धातोः व्यापारमात्रवाचकत्वे पर्यायत्वमपि स्यात्। त्यजि गमिप्रभृतीनां त्यजधातोरपि व्यापारो अर्थः गमधातोरपि व्यापारः अर्थः इति चेत् एकार्थवाचकत्वरूपपर्यायत्वं त्यजि गमि प्रभृतीनां स्यात्। अतः एतादृशदोषद्वये सद्भावात् फलसामान्यलाभेपि फलविशेषलाभः न भवति द्वितीयया। एवं त्यजिगमि प्रभृतीनां व्यापारवाचकत्वाविशेषात् पर्यायत्वं स्यात् इति दोषद्वयं वर्तते। अतः एतद् दोषद्वयपरिहारार्थं फलविशेषावच्छिन्नव्यापारे एव धात्वर्थः इति वक्तव्यम्। तवापि गम्यते ग्रामः इत्यादौ ग्रामादेः संयोगादिफलशालित्वं कुतः प्रतीयते इति चेत् भवतु फलविशेषावच्छिन्नव्यापारवाचकत्वे पूर्वं भवता अनुपत्तिः उक्ता आसीत्। चैत्रेण ग्रामो गम्यते इत्यत्र संयोगावच्छिन्नव्यापारस्यैव धात्वर्थत्वात् संयोगरूपफलाश्रयत्वं ग्रामे कथं प्रतीयेत फलस्य धात्वर्थत्वाभावादिति अनुपत्तिः पूर्वम् उद्घाटिता। तस्याः अनुपत्तेः भवन्मते कः परिहारः इति चेत् तवापि गम्यते ग्रामः इत्यादौ ग्रामादेः संयोगादिफलशालित्वं कुतः प्रतीयते इति चेत् तदवच्छिन्नव्यापारवाचि धातुसमभिव्याहारादेव प्रतीयते। संयोगावच्छिन्नव्यापारवाचक गमधातुसमभिव्याहारमहिम्ना ग्रामस्य संयोगरूपफलशालित्वं प्रतीयते ग्रामं गच्छति इत्यत्र। एवं ग्रामं त्यजति इत्यत्र विभागावच्छिन्नव्यापारवाचि धातुसमभिव्याहारमहिम्ना विभागरूपफलशालित्वं ग्रामस्य प्रतीयते। तदवच्छिन्नव्यापारवाचि धातुसमभिव्याहारादेव संयोगविभागादिरूपफलविशेषशालित्वं प्रतीयते इति ब्रूमः। तत्र उदाहरणं यथा इष्टसाधनत्व वाचकाद्विधेरेव स्वर्गकामादिपदसमभिव्याहारात् स्वर्गादिजनकत्वम्। इदानीं स्वर्गकामः यजेत इति एकं वाक्यं वर्तते। लिङ् प्रत्ययस्य इष्टसाधनत्वमर्थः। इष्टसाधनत्वस्य यागे अन्वये सति यागः इष्टसाधनम् इत्येव प्रतीयते। परन्तु स्वर्गरूप इष्टसाधनत्वं कथं प्रतीयते इति शङ्कायां यजेत स्वर्गकामः इति स्वर्गवाचकपदसमभिव्याहारात् स्वर्गरूप इष्टसाधनत्वं प्रतीयते इति यथा स्वीक्रियते तद्वत् द्वितीयया संयोगरूपफलाश्रयत्वं ग्रामस्य कथं प्रतीयते इति चेत् फलावच्छिन्नव्यापारवाचक
ಧಾತು ಸಂಯೋಗರೂಪ ಫಲಾವಚ್ಛಿನ್ನ ವ್ಯಾಪಾರವಾಚಕ ಧಾತು ಸಮವ್ಯಯಾಹಾರ ಮಹಿಮ್ನ ಸಂಯೋಗರೂಪ ಫಲಾಶ್ರಯತ್ವಂ ಪ್ರತೀಯತೆ. ಇಷ್ಟಫಲಯೋಃ ಇಷ್ಟಫಲತ್ವಾಭ್ಯಾಂ ಸ್ವರ್ಗತ್ವ ಸಂಯೋಗತ್ವಾಭ್ಯಾಂ ವಾ ಇತ್ಯನ್ಯೇತತೆ. ಭವತು ನಾಮ ಸ್ವರ್ಗಕಾಮೋ ಯಜೇತ ಇತ್ಯತ್ರ ಇಷ್ಟಸಾಧನತ್ವಂ ಲಿಂಗಾ ಬೋಧ್ಯತೆ. ತತ್ರ ಇಷ್ಟಂತೂ ಸ್ವರ್ಗ ಏವ. ಇಷ್ಟಸ್ಯ ಸ್ವರ್ಗಸ್ಯ ಸ್ವರ್ಗತ್ವೇನ ಬೋಧೋ ವಾ ಇಷ್ಟತ್ವೇನ ಬೋಧೋ ವಾ ಏವಮೇವ ಅತ್ರ ಸಂಯೋಗರೂಪ ಫಲಶಾಲಿತ್ವಂ ಬೋಧ್ಯತೆ. ಅತ್ರ ಸಂಯೋಗತ್ವೇನ ಸಂಯೋಗಃ ಬೋಧ್ಯತೆ ವಾ ಫಲತ್ವೇನ ಬೋಧ್ಯತೆ ವಾ ಇತಿ ವಿಚಾರಸ್ತು ಅನ್ಯಃ. ಪರಂತು ಸಮವ್ಯಯಾಹಾರ ಮಹಿಮ್ನ ಸಂಯೋಗರೂಪ ಫಲವಿಶೇಷಾಶ್ರಯತ್ವಂತು ಬೋಧಯಿತುಂ ಶಕ್ಯತೆ ಏವ. ಯಥಾ ವಾ ಸ್ವರ್ಗಕಾಮಪದ ಸಮವ್ಯಯಾಹಾರ ಮಹಿಮ್ನ ಸ್ವರ್ಗಸಾಧನತ್ವಂ ಪ್ರತೀಯತೆ ತದ್ವತೆ. ತದನಂತರಂ ಅಸ್ತು ವಾ ಬುದ್ಧಿವಿಷಯವಾಚಕ ತದಾದೇರಿವ ಪ್ರಕೃತ್ಯರ್ಥತಾವಚ್ಛೇದಕ ಫಲತಚ್ಛಾಲಿವಾಚಕ ಆಖ್ಯಾತಕೃತೋರಪಿ ವಿಶೇಷರೂಪೇಣ ಬೋಧಕತ್ವಂ. ಇದಾನಿಂ ಅನ್ಯದೇತದೆ ಇತ್ಯುಕ್ತೆ ಫಲಸ್ಯ ಫಲತ್ವೇನ ವಾ ಪ್ರತೀತಿರ್ಭವತು ವಿಶೇಷರೂಪೇಣ ವಾ ಪ್ರತೀತಿರ್ಭವತು ಇತಿ किल उक्तम्. एतत्तु अनुभवविरुद्धं भवति. ग्रामं गच्छति इत्यादौ ग्रामनिष्ठसंयोगजनकव्यापारः इति संयोगस्य संयोगत्वेनैव प्रतीतेः अनुभवसिद्धत्वात् फलत्वेन प्रतीतिः न अनुभवसिद्धा. अतः संयोगत्वेन रूपेणैव संयोगे द्वितीयायाः शक्तिः वक्तव्या. तथा सति अनेकशक्तिकल्पना गौरवं. तत्र गमुधातुसंव्ययाहारस्थले द्वितीयायाः संयोगे शक्तिः, त्यजधातुसंव्ययाहारस्थले द्वितीयायाः विभागे शक्तिः इति विशेषरूपेण संयोगस्य बोधाङ्गीकारे विशेषरूपावच्छिन्नानाम् अनेकत्वात् एकस्याः द्वितीयायाः अनेकेषु अर्थेषु शक्तिकल्पनम् इति शक्त्यानन्त्यं स्यात् इति शङ्का जायते. तदर्थं वदति इदानीं फलत्वेन बोधे अनुभवविरोधः, विशेषरूपेण बोधे शक्त्यानन्त्यम् इति शङ्काद्वयं. तत्परिहारार्थम् अस्तु वा बुद्धिविषयवाचक तदादेरिव व्युत्पत्तिवशादेव प्रकृत्यर्थतावच्छेदक फल तच्छालिवाचक आख्यातकृतोरपि विशेषरूपेण बोधकत्वम्. अत्र तच्छब्दः वर्तते. तच्छब्दस्य तावत् बुद्धिविषय अर्थे शक्तिः इति स्वीक्रियते. पूर्वं बुद्धिस्थः यः पदार्थः स एव तच्छब्देन बोध्यते इत्युक्तं. तत्र बुद्धिस्थाः पदार्थास्तु अनेके भवन्ति. घटोपि कदाचित् बुद्धिस्थो भवेत्, पटोपि कदाचित् बुद्धिस्थो भवेत्. यदि घटः बुद्धिस्थो भवति तदानीं सः इति पदं घटवाचकं, पटः बुद्धिस्थो भवति चेत् सः इति पदं पटवाचकम्. एवञ्च बुद्धिस्थानां घटपटादीनाम् अनेकत्वात् अनेकेषु अर्थेषु तच्छब्दस्य शक्तिः वक्तव्या भवति इति शङ्कायां तत्र किं समाधानमुच्यते? बुद्धिविषयत्व उपलक्षिते शक्तिः इति स्वीक्रियते. अत्र घटपटादीनाम् अर्थानाम् अनेकत्वेपि तेषु बुद्धिविषयत्वम् इति धर्मः एको वर्तते. अतः बुद्धिविषयत्वरूप एकधर्मोपलक्षिते अर्थे शक्तिः इति यथा स्वीक्रियते, अतः शक्त्यानन्त्यं न भवति. तद्वत् प्रकृतेपि प्रकृत्यर्थतावच्छेदक फल तच्छालिवाचक आख्यातकृतेरपि विशेषरूपेण बोधकत्वं. फलत्वेन रूपेण अनुगमं कृत्वा बुद्धिविषयत्वेन रूपेण संयोगविभागादिरूपाणां फलानाम् अन्वयं कृत्वा अथवा फलत्वेन रूपेण तेषां फलानां द्वितीया शक्यत्वं स्वीक्रियते. यथा वा तच्छब्दस्य वाच्यार्थानाम् अनेकत्वेपि बुद्धिविषयत्वेन एकरूपेण घटपटादिषु अनेकेषु अर्थेषु शक्तिः स्वीक्रियते, तथा फलानां संयोगविभागादीनाम् अनेकत्वेपि फलत्वेन रूपेण एकत्वम् अस्ति. अतः
फलत्वेन रूपेण फलयुक्तशक्तिस्वीकारे न काचित् क्षतिः। व्युत्पत्तिवशादेव प्रकृत्यर्थतावच्छेदक फल तच्छाली वाचक आख्यात कृतोरिपि यथा तत्शब्दस्य बुद्धिविषयत्वेन रूपेण घटपटादिषु अर्थेषु शक्तिः स्वीक्रियते चेत् शक्त्यानन्त्यं न भवति, तथा प्रकृतेपि फलत्वेन रूपेण संयोगविभागादिषु शक्तिस्वीकारे शक्त्यानन्त्यं न भवति, शक्यतावच्छेदकस्य फलत्वस्य एकत्वात्। अत्र प्रकृत्यर्थतावच्छेदकफल इति वर्तते। प्रकृतिर्नाम गच्छति इत्यत्र तिप्रत्ययस्य प्रकृतिः गमुधातुः, अतः गमुधात्वर्थतावच्छेदकं यत् फलं तादृशफलं फलत्वेन रूपेण बोध्यते इति कृत्वा शक्त्यानन्त्यरूपदोषः न भवति इति। अनन्तरम् अपि च धात्वर्थतावच्छेदकफलशालित्वं कर्मत्वं न तु धात्वर्थजन्यफलशालित्वमात्रं, किञ्च अत्र कर्मत्वं धात्वर्थजन्यफलशालित्वम् इति केचिदाहुः। तथा सति किं भवेत्, ग्रामं गच्छति चैत्रः इत्यत्र गमनक्रियया चैत्रस्य ग्रामस्य च संयोगः जायते। एवं गमनक्रियया चैत्रस्य पूर्वदेशस्य च विभागः जायते। पूर्वस्माद्देशात् ग्रामं गच्छति इत्यत्र गमनक्रियाजन्यफलशालित्वं कर्मत्वम् इत्युक्तौ गमनक्रियाजन्यविभागरूपफलशालित्वं पूर्वदेशस्य अस्ति इति कृत्वा यदा असौ देवदत्तः ग्रामं गच्छति तदा देवदत्तः पूर्वदेशं गच्छति इत्यपि प्रयोगः स्यात्। अतः धात्वर्थतावच्छेदकफलशालित्वं कर्मत्वम् इति वक्तव्यम्। अत्र गमुधातोः संयोगावच्छिन्नव्यापारे एव धात्वर्थः भवति। धात्वर्थतावच्छेदकं फलं संयोगः, यद्यपि व्यापारजन्यं फलं विभागोपि भवति, विभागस्य तु धात्वर्थतावच्छेदकत्वं नास्ति। अतः धात्वर्थजन्यफलशालित्वम् इत्युक्ते विभागमादाय पूर्वदेशस्य कर्मत्वापत्तिः, तद्वारणाय धात्वर्थतावच्छेदकफलशालित्वं कर्मत्वम् इति वक्तव्यं, न तु धात्वर्थजन्यफलशालिता मात्रं। गमिपत्योः कर्मत्वस्य पूर्वस्मिन् देशे चैत्रः ग्रामं गच्छति पतति इत्यत्रापि कर्मत्वस्य पूर्वस्मिन् देशे आपत्तिः, त्यजेस्य उत्तरस्मिन् देशे स्पन्देः पूर्वापरदेशयोः प्रसङ्गात्। एवं त्यजधातुः यदा ग्रामं त्यजति इति प्रयोगः वर्तते, तेन त्यागेन पूर्वदेशविभागः उत्तरदेशसंयोगस्य जायते। अत्र उत्तरदेशसंयोगमादाय तत्र ग्रामं त्यजति इति उत्तरदेशं त्यजति इति प्रयोगः स्यात्। तद्वारणार्थं त्यजधातोः विभागावच्छिन्नव्यापारः अर्थः इति वक्तव्यम्। फलावच्छिन्नव्यापारबोधकत्वादेव च धातूनां सकर्मकत्वव्यवहारः। धातूनां सकर्मकत्वं तु फलावच्छिन्नव्यापारबोधकत्वं। यथा वा त्यजधातोः विभागावच्छिन्नव्यापारबोधकत्वात् सकर्मकत्वं, गमुधातोः संयोगावच्छिन्नव्यापारबोधकत्वात् सकर्मकत्वं। यतते इत्यादि धातूनां, यतते स्वपिति इत्यादि धातूनां केवलं व्यापारवाचकत्वमेव अस्ति, फलावच्छिन्नव्यापारवाचकत्वं नास्ति इति तेषाम् अकर्मकत्वम् इति अङ्गीक्रियते। यदि फलावच्छिन्नव्यापारवाचकत्वं धातोः अङ्गीक्रियते, फलावच्छिन्नव्यापारवाचकत्वमेव च सकर्मकत्वम् इत्युच्यते वा, तर्हि जानात्यादेः सकर्मकत्वं कथं? चैत्रः घटं जानाति इत्यत्र ज्ञाधातोः घटकर्मकत्वं वर्तते। अत्र ज्ञाधातोस्तु ज्ञानमेव अर्थः, न तु फलावच्छिन्नव्यापारो अर्थः। अतः
व्यापारवाचकत्वाभावात् जानाति इच्छति इत्यादीनां सकर्मकत्वं कथम् इति चेत् किञ्च जानाति इच्छति इत्यादि स्थले घटं जानाति इत्यत्र घटस्य धातु तथावच्छेदक फलाश्रयत्वाभावात् कर्मत्वं वा कथं भवितुमर्हति इति शङ्कायां समाधानमाह। भाक्तस्तु जानात्यादेः सकर्मकत्वो व्यवहारः। तेषां ज्ञानवाचकत्वमेव वर्तते, फलावच्छिन्नव्यापारवाचकत्वं नास्ति, अतः तेषां सकर्मकत्वं नास्त्येव। परन्तु गौणतया सकर्मकत्वव्यवहारः लोके क्रियते। तादृशप्रयोगे एव च कर्मप्रत्ययाः। एवञ्च तादृशप्रयोगे नाम इदानीं चैत्रः ग्रामं गच्छति इति प्रयोगः मुख्यः, चैत्रः घटं जानाति इति प्रयोगः अमुख्यः। भाक्तः इति उक्तं किल भवता, भाक्तस्तु जानात्यादेः सकर्मकत्वव्यवहारः इति उक्तम्। एतेन चैत्रः घटं जानाति इत्यादि प्रयोगः भाक्तः, चैत्रः ग्रामं गच्छति इत्यादि प्रयोगः मुख्यः इति आगतम्। एवञ्चेत् तर्हि कर्मप्रत्ययः कर्मार्थकद्वितीया विभक्तिर्वा कर्मणि लकारो वा कथं भवति इति चेत् तादृशप्रयोगे एव च मुख्यप्रयोगे भाक्तप्रयोगे मुख्यभाक्तसाधारण सकर्मकव्यवहारविषय धातुयोगे इत्यर्थः। सकर्मकत्वमिति व्यवहारः यस्य धातोः मुख्यतया वा अमुख्यतया वा भवति तादृशधातुयोगे एव कर्मार्थकद्वितीयादिप्रत्ययाः भवन्ति इति अर्थः। तादृशप्रयोगे एव च कर्मप्रत्ययाः। तत्र च द्वितीयया आधेयत्वम् अभिधीयते। इदानीं फलावच्छिन्नव्यापारवाचकत्वं चैत्रो ग्रामं गच्छति इत्यत्र आगतम्। इदानीं तु द्वितीया विभक्तेः कोऽर्थः इति चेत् प्राचीनमते तु व्यापारमात्रं धात्वर्थः इति मते संयोगविभागादिरूपं फलं द्वितीयार्थः। अस्य तु फलस्य तु धातुनैव लाभात् द्वितीयायाः अननिलभ्यम् आधेयत्वमर्थः। तथा च चैत्रः ग्रामं गच्छति इत्यत्र द्वितीयायाः आधेयत्वमर्थः। आधेयत्वे ग्रामस्य निरूपितत्वसम्बन्धेन अन्वयः, आधेयत्वस्य च आश्रयतासम्बन्धेन धात्वर्थतावच्छेदकफले अन्वयः। तथा च चैत्रनिरूपित आधेयत्वाश्रय संयोगावच्छिन्न व्यापारानुकूलकृतिमान् चैत्रः इति बोधः। ग्रामनिरूपित आधेयत्वाश्रय संयोगावच्छिन्न व्यापारानुकूलकृतिमान् चैत्रः इति बोधो जायते। तदेवाह तत्र च द्वितीयया आधेयत्वम् अभिधीयते। तच्च आकाङ्क्षावैचित्र्यात् धातुर्थतावच्छेदकफले अन्वेति। यद्यपि फलावच्छिन्नं व्यापारे एकदेशः फलम्, एकदेशे फले द्वितीयार्थ आधेयत्वस्य कथम् अन्वयः इत्युक्ते आकाङ्क्षावैचित्र्यात्, व्युत्पत्तिवैचित्र्यात्। एतादृशस्थले पदार्थतावच्छेदक अन्वयत्वमेव आकाङ्क्षा, तत्रैव आकाङ्क्षा स्वीक्रियते। अत एव च अस्याः पदार्थान्वित आधेयत्वबोधिकायाः सप्तम्या भेदः। यदुपरि यदि द्वितीयार्थः आधेयत्वं तस्य धातुर्थे अन्वयः इति स्वीक्रियते तर्हि सप्तम्याः द्वितीयायाश्च को भेदः इति। यथा भूमौ तत्र भूमौ पतति इति प्रयोगः वर्तते मन्यताम्। इदानीं भूतले घटः अस्ति इति मन्यताम्। एतादृशभूतले घटः इत्यत्र सप्तम्याः आधेयत्वमर्थः। अथवा भूमौ पतति इत्यत्र सप्तम्याः आधेयत्वमर्थः। एवं भूमिं गच्छति अथवा भूमिं पतति इत्यत्रापि द्वितीयायाः आधेयत्वमर्थः। तर्हि सप्तम्याः द्वितीयायाः उभयोरपि आधेयत्वार्थकत्वे द्वितीयायाः सप्तम्याश्च को भेदः। ग्रामे गच्छति ग्रामं गच्छति इति कथं को भेदः इति तत्राह
द्वितीया विभक्तिस्थले द्वितीयार्थाधेयत्वस्य धात्वर्थतावच्छेदकफले अन्वयः, सप्तम्यर्थाधेयत्वस्य तु धात्वर्थक्रियायामेव अन्वयः इति भेदः वर्तते। अत एव च अस्याः पदार्थान्विताधेयत्वबोधिका, सप्तमी स्थले पदार्थे एव सप्तम्यर्थाधेयत्वान्वयः, द्वितीयास्थले तु द्वितीयार्थाधेयत्वस्य धात्वर्थे एकदेशफले अन्वयः इति भेदो अस्ति। अस्तु वा कर्माख्यातस्यैव द्वितीयाया अपि फलमर्थः। इदानीं द्वितीयायाः आधेयत्वमर्थः इति एतावता उपपादितम्। अस्तु वा इति पक्षान्तरम्। कर्माख्याते यथा वा कर्माख्यातस्य फलमर्थः तथा द्वितीयायापि संयोगविभागादिरूपं फलमेव अर्थः। तर्हि फलमेव अर्थश्चेत् अस्य फलस्य कुत्र अन्वयः इति चेत् तत्राह स्याद्वा फलव्यापारयोः पृथगेव शक्तिः। द्वितीयाया फलमेव अर्थः स्याद्वा फलव्यापारो पृथगेव धात्वर्थो विशिष्टस्तु अन्वयलभ्यः। अत्र काचन अनुपत्तिरस्ति। द्वितीयायाः फलं यदि अर्थः तर्हि धातोर्वि फलावच्छिन्नव्यापारो अर्थः भवति। एवञ्च फलस्य द्विधाभानम् इति अनुपत्तिः जायते। तदर्थं वदति द्वितीयायाः आधेयत्वमर्थश्चेत् फलावच्छिन्नव्यापारः धातुर्थः तदेकदेशे फले द्वितीयार्थान्वयः इति अनुपत्तिरस्ति। द्वितीयायाः फलमर्थश्चेत् द्वितीयार्थतया धातुर्थतया च फलस्य भानम् इति द्विधाभानम् अङ्गीकरणीयमिति अनुपत्तिर्वर्तते। अतः एतादृश अनुपत्तिद्वयं पर्यालोच्य पक्षान्तरं वदति स्याद्वा फलव्यापारो पृथगेव धात्वर्थौ, धातोः संयोगः व्यापारस्य पृथक् पृथक् अर्थः। द्वितीयायासु आधेयत्वमेव अर्थः, आधेयत्वस्य संयोगे धात्वर्थे अन्वयः। अतः एकदेशान्वयरूपदोषो नास्ति। परन्तु फलविशिष्टव्यापारबोधः कथं भवति इति चेत् विशिष्टस्तु अन्वयलभ्यः, अन्वयबललभ्यः, आकाङ्क्षाबलः लभ्यते। एवञ्च धातोः फलं व्यापारस्य अर्थः, फले द्वितीयार्थ आधेयत्वान्वयः, फलस्य तु जनकत्वसम्बन्धेन व्यापारे अन्वयः। अतः फलजनकव्यापारः अन्वयबलात् लभ्यते इति एतावता परिसमाप्तमासीत्। तदुपरि द्वितीयायाः परसमवेतत्वमपि अर्थः इति वक्तव्यं। तच्च परसमवेतत्वं धात्वर्थव्यापारे अन्वयति इत्यपि वक्तव्यम्। अन्यथा को दोषः इति चेत् भूमिं प्रयाति विहगः विजहाति महीरुहं न तु स्वात्मानम् इति प्रयोगः वर्तते। अत्र पक्षी वृक्षात् भूमिं प्रति आगच्छति, तदानीं विहगः पक्षी भूमिं प्रयाति इति प्रयोगो अस्ति। अत्र धातोः संयोगावच्छिन्नव्यापारो अर्थः अथवा संयोगो व्यापारस्य अर्थः। संयोगे भूमिपदोत्तर द्वितीयार्थ आधेयत्वस्य अन्वयः, भूमिनिष्ठ संयोगजनक व्यापारानुकूल कृतिमान् विहगः इति बोधः अत्र वक्तव्यः। इदानीं विजहाति महीरुहम् इत्यत्र विजहाति इत्यत्र धातोः विभागावच्छिन्नव्यापारो अर्थः। तथा च महीरुगवृत्ति विभागजनक व्यापारानुकूलकृतिमान् विहगः इति बोधः। एतादृशस्थले भूमिं प्रयाति विहगः न स्वात्मानम् इति प्रतीतिरस्ति। अयं भव एवं न स्वात्मानम् इत्यत्र स्वात्मनिष्ठ फलजनकत्वाभावः गमनक्रियायां प्रतीयते। भूमिनिष्ठ
संयोगजनिका विहगनिष्ठा गमनक्रिया भवति, परन्तु स्वनिष्ठ संयोगजनिका न भवति इति न स्वस्मादित्यनेन लभ्यते। अत्र सन्देहो जायते। अत्र विहगनिष्ठ क्रियया भूमेः विहगस्य च संयोगो जायते। विहगनिष्ठक्रियया विहगस्य भूमेश्च संयोगो जायते। तादृशसंयोगरूपफलाश्रयत्वं यथा विहगस्य वर्तते, यथा भूमेर्वर्तते, तथा विहगस्यापि वर्तते इति गमनक्रियाजन्य संयोगरूपफलाश्रयतया भूमेः यथा कर्मत्वं, तथा तादृश संयोगस्य द्विनिष्ठतया संयोगाश्रयत्वरूपं कर्मत्वं विहगस्यापि अस्ति इति कृत्वा विहगनिष्ठक्रियायाः भूमिनिष्ठसंयोगजनकत्ववत् स्वात्मनिष्ठसंयोगजनकत्वमपि अस्ति इति स्वात्मनिष्ठसंयोगजनकत्व अभावबोधकस्य न स्वात्मानम् इति वाक्यस्य कथं प्रामाण्यं भवेत्। अतः तस्य वाक्यस्य प्रामाण्यसम्पादनार्थं द्वितीयायाः परसमवेतत्वमपि अर्थः। अत्र परः इत्यनेन द्वितीया प्रकृत्यर्थापेक्षया यः परः तत्समवेतत्वं क्रियायाम् अन्वेति इत्यर्थः। इदानीं अत्र गमनरूपा क्रिया विहगनिष्ठा भवति। सा च विहगनिष्ठा क्रिया द्वितीया प्रकृतिभूम्यपेक्षया अन्यस्मिन् विहगे वर्तते, अतः परसमवेता भवति। एवञ्च भूमिं प्रयाति विहगः इति वाक्यात् भूमिनिष्ठसंयोगजनिका भूमिभिन्नसमवेता च या क्रिया तदाश्रयः विहगः इति बोधः जायते। एवञ्च विहगनिष्ठक्रियायां भूमिनिष्ठसंयोगजनकत्वं भूमिभिन्नविहगनिष्ठत्वं च वर्तते इति उपपत्तिर्भवति। न तु स्वात्मानमित्यत्र स्वात्मनिष्ठसंयोगजनिका स्वात्मभिन्ननिष्ठा या क्रिया इति बोधो वक्तव्यः। अत्र स्वात्मपदेन विहग एव गृह्यते। एवञ्च विहगनिष्ठक्रियायां विहगनिष्ठभूमिसंयोगजनकक्रियायां विहगभिन्ननिष्ठत्वं नास्ति इति कृत्वा विहगभिन्ननिष्ठत्वविशिष्ट कर्मत्वं स्वात्मनः न भवति इति न तु स्वात्मानमिति प्रयोगस्य उपपत्तिः। एतादृशप्रयोगस्य उपपत्त्यर्थं क्रियान्वयी परसमवेतत्वमपि द्वितीयार्थः इति वक्तव्यम्। इयांस्तु विशेषः यद्यत् परत्वं सुपाप्रकृत्यर्थाद्यापेक्षिकं तिङादिना च स्वार्थफलाश्रयापेक्षिकं प्रत्याय्यते। अत्र प्रकृत्यर्थापेक्षया परत्वं तावत् सुपाप्रत्याय्यते। भूमिं गच्छति विहगः इत्यत्र परत्वं प्रकृत्यर्थभूम्यपेक्षया परत्वं प्रत्याय्यते। तिङा च इदानीं चैत्रेण गम्यते ग्रामः, विहगेन भूमिः गम्यते इत्यत्र तिङा तावत् स्वार्थफलाश्रयापेक्षया अत्र स्वार्थफलांशे विशेषीभूता या व्यक्तिः भूमिः तदपेक्षया परत्वं बोध्यते इति यावत्। एवञ्च द्वितीयया स्वप्रकृत्यर्थापेक्षया यः परः तत्समवेता क्रिया बोध्यते। तिङादिना च कर्मविहिततिङादिना च भूमिः विहगेन गम्यते इत्यत्र कर्मार्थे विहिततिङ्प्रत्ययेन च तिङर्थफलाश्रयापेक्षया यः परः तत्समवेतत्वं क्रियायां बोध्यते इति फलितं। तथा च भूमिं
प्रयाति विहगः इति वाक्यात् भूमिनिष्ठ संयोगजनिका भूमिभिन्नसमवेता च या क्रिया तदाश्रयः विहगः इति बोधो जायते। विहगेन भूमिर्गम्यते इत्यत्र तु विहगकर्तृका या क्रिया भूमिभिन्नसमवेता च तज्जन्यफलाश्रयः संयोगाश्रयः भूमिः इति सार्धबोधो भवति। तदेव तिङादिना च स्वार्थफलाश्रयापेक्षिकं प्रत्यायते। घटं जानाति इच्छति कुरुते चैत्रः मैत्रेण ज्ञायते इष्यते क्रियते घटः इत्यादौ सविषयकपदार्थाभिधायि धातुयोगे कर्मप्रत्ययेन यथायथं विषयित्वं विषयत्वञ्च। इदानीं तु सविषयार्थकधातुसमव्यवहारे द्वितीयायाः कोऽर्थः इति विचार्यते। गच्छति त्यजति इत्यादयस्तु सविषयार्थबोधकाः न भवन्ति धातवः। घटं जानाति इच्छते कुरुते इत्यादयस्तु सविषयार्थबोधकाः ज्ञान इच्छाकृतीनां सविषयत्वात्। एतादृशस्थले द्वितीयायाः विषयित्वमर्थः। इदानीं घटं जानाति इत्यत्र द्वितीयायाः विषयित्वमर्थः। तत्र घटस्य निरूपितत्वसम्बन्धेन अन्वयः, विषयित्वस्य आश्रयतासम्बन्धेन ज्ञाने अन्वयः, धातुर्थे अन्वयः। एवञ्च घटनिरूपितविषयित्वाश्रय ज्ञानाश्रयश्चैत्रः। एवं घटनिरूपितविषयित्वाश्रय इच्छाश्रयः चैत्रः, घटनिरूपितविषयित्वाश्रय कृत्याश्रयः चैत्रः इति घटं जानाति इच्छति कुरुते चैत्रः इति वाक्यात् बोधः। चैत्रेण घटः ज्ञायते इष्यते क्रियते इति वाक्यार्थो तत्र तावत् कर्मप्रत्ययस्य आख्यातस्य कर्माख्यातस्य विषयत्वमर्थः। अत्र चैत्रेण इति तृतीयायाः आधेयत्वमर्थः। तस्य धातुर्थे ज्ञाने अन्वयः, ज्ञानस्य निरूपितत्वसम्बन्धेन कर्माख्यातार्थविषयत्वे अन्वयः, विषयत्वस्य घटे अन्वयः। तथा च मैत्रवृत्ति ज्ञाननिरूपितविषयत्वाश्रयो घटः, मैत्रवृत्ति इच्छानिरूपितविषयत्वाश्रयो घटः, मैत्रवृत्ति कृतिनिरूपितविषयत्वाश्रयो घटः इत्येवं बोधः। तदेव कर्मप्रत्ययेन यथायथं विषयित्वं विषयत्वञ्च यथाक्रमं द्वितीयया विषयित्वं कर्माख्यातेन विषयत्वं बोध्यते। कर्तृतिङा स्वाश्रयत्वं तृतीयया च आधेयत्वं बोध्यते। तदेव चैत्रो जानाति इत्यत्र तिङ् प्रत्ययस्य आश्रयत्वमर्थः, ज्ञाननिरूपित आश्रयत्ववान् चैत्रः इति। चैत्रेण ज्ञायते इत्यत्र तृतीया विभक्तेः आधेयत्वमर्थः, तस्य ज्ञाने अन्वयः। अन्वयबोधे तु अयं विशेषः यदेकत्र कर्तरि आश्रयत्वम्। इदानीम् अन्वयबोधे विशेषं वदति। चैत्रः घटं जानाति इत्यत्र चैत्रे आश्रयत्वं बोध्यते। आश्रयत्वे धातुर्थज्ञानस्य निरूपितत्वसम्बन्धेन अन्वयः। तत्र क्रिया धातुर्थक्रियायां ज्ञानरूपक्रियायां द्वितीयार्थविषयित्वस्य अन्वयः। अतएव तत्र विषयित्वम् इति उक्तवान्। तत्र कर्मविशेषणं विषयित्वे च घटरूपकर्मविशेषणं भवति। कुत्र? चैत्रः घटं जानाति इत्यत्र। अन्यत्र नाम चैत्रेण घटो ज्ञायते इत्यत्र घटः कर्म, तत्र आख्यातार्थविषयता विशेषणतया अन्वयति। आख्यातार्थविषयतायां धातुर्थज्ञानं निरूपितत्वसम्बन्धेन अन्वयति। तत्र क्रिया, तत्र ज्ञानरूपक्रियायाम् आधेयत्वं तृतीयार्थ आधेयत्वं विशेषणं। तृतीयार्थाधेयत्वे कर्ता चैत्रः विशेषणं। तथा च चैत्रेण ज्ञायते घटः इत्यत्र चैत्रवृत्ति ज्ञाननिरूपितविषयताश्रयो घटः इति बोधः। ज्ञातो ज्ञात नष्टः इत्यादौ तु अत्र ज्ञातः इति कर्मणि तप्रत्ययः, ज्ञाता इति कर्तरि तृच्
नष्टः इत्यपि कर्मणि तप्रत्यय एव। एतादृशस्थले कर्तृकर्म कृतां कर्मार्थककृत्प्रत्ययानां विषय आश्रय प्रतियोगिबोधकत्वं ज्ञातो घटः इत्यत्र तप्रत्ययस्य विषयो अर्थः ज्ञानविषयो घटः इति यावत्। ज्ञाता घटः इत्यत्र तृच् प्रत्ययस्य आश्रयः अर्थः ज्ञाता चैत्रः इत्यत्र तृच् प्रत्ययस्य आश्रयो अर्थः ज्ञानाश्रयश्चैत्रः इति बोधः। नष्टो घटः इत्यत्र तप्रत्ययस्य प्रतियोगी अर्थः नाशप्रतियोगी घटः इति बोधः। यतते इत्यादौ यत्यादिना उपस्थिते यत्ने विषयित्वेन नान्वयः भवतु। नाम इदानीं चैत्रः यतते इति वर्तते, अत्र धातोः यत्नः अर्थः सोऽपि सविषयकपदार्थे एव, परन्तु ज्ञानापेक्षया यत्नस्य विशेषो वर्तते। सविषयकत्वे सत्यपि ज्ञाधातुर्थयोगे द्वितीयायाः विषयित्वं यथा अर्थः तद्वत् यतधातुयोगे द्वितीयायाः विषयित्वं नार्थः। तदा घटं यतते इति प्रयोगः स्यात्। घटं यतते इति प्रयोगः यतो नास्ति, अतः यत्ने विषयित्वतात्पर्येण द्वितीयायाः प्रयोगः न भवति, नान्वयः। तर्हि उद्देश्यत्वेन अन्वयः भवितुमर्हति, परन्तु उद्देश्यत्ववाचकचतुर्थी एव भवेत्। तदानीं भोजनाय यतते चैत्रः इति प्रयोगः भवति, न तु भोजनं यतते इति प्रयोगो नास्ति। अतः उद्देश्यत्वेनैव यत् धातु उपस्थापिते यत्ने पदार्थान्तरस्य अन्वयः वक्तव्यः, तथा तु उद्देश्यत्ववाचिका चतुर्थी एव साधुः। भोजनाय यतते इति प्रयोगः भोजनोद्देश्ये यत्नवान् इति। यदि तु धात्वर्थे यत्ने विषयित्वम् अन्वियात् तर्हि भोजनविषयकयत्नवान् इति भवेत्। तदानीम् अभुञ्जानेऽपि चैत्रे भोजनं यतते इति प्रयोगः स्यात्। अतः अभुञ्जानेऽपि पुरुषे भोजनाय यतते इति प्रयोगः यतः वर्तते, तस्मात् उद्देश्यत्वेनैव इतरपदार्थस्य क्रियायां यत्नरूपक्रियायाम् अन्वयः भवति इति। भोजनसाध्यकप्रवृत्तिविरहेपि अभुञ्जानेऽपि नाम भोजनसाध्यकप्रवृत्तिविरहेपि भोजन उद्देश्यकप्रवृत्तिमति भोजनाय यतते इति प्रयोगः भवति, भोजनं करोति इति प्रयोगस्तु न भवति। अतः उद्देश्यत्वेनैव अन्वयः यतधात्वर्थयोगे इति पर्यवसितम्। एतावता निर्विषयक अर्थवाचकधातुयोगे द्वितीयायाः धातोस्य को अर्थः, सविषयकधातुयोगे द्वितीयायाः धातोस्य कः अर्थः, परस्पर अन्वयस्य कथं भवति इति सर्वम् उपपादितम्। इतः परं मण्डनमिश्राणां मतम् अनूद्य द्वितीयार्थं धात्वर्थं च मण्डनमिश्रोक्तम् अनूद्य दूषयिष्यति। तत् श्वः। धातोरर्थः फलम् अनुकूलव्यापारः व्यापारमात्रं वा आख्यातस्य। एतावत्पर्यन्तम् आख्यातार्थः नैयायिकमतानुसारेण विवेचितः, वैयाकरणानां मतमपि अनूद्य तत्र युक्तायुक्तविवेचनं कृतम्। इतः परं मीमांसकेषु प्राचीनः मण्डनमिश्रः धातोः आख्यातस्य च अन्यमर्थं प्रतिपादयति। अतः तन्मतं विस्तरेण अनूद्य तत्र दूषणार्थम् आरभते। मण्डनमिश्राः प्राहुः गच्छति पचति इत्यादौ धातोः गमु पचि प्रभृतिधातोः फलमर्थः, गमुधातोः संयोगरूपं फलमर्थः, धातूत्रस्य तिप्रत्ययस्य आख्यातस्य अनुकूलव्यापारः अर्थः अथवा व्यापारमात्रं वा अर्थः आख्यातस्य। पूर्वं तु
फलावच्छिन्नव्यापारो धातुर्थः आख्यातस्य प्रयत्नः अर्थः इति नैयायिकमतमुक्तं। मंडलमिश्राभिप्रायस्तु धातोः फलमेव अर्थः इति। विकृत्यादिरूपं फलं संयोगादिरूपं फलं च अर्थः। तत्र उदाहरणं दीयते। गच्छति इत्यत्र गमधातोः संयोगरूपं फलं संयोगत्वेन रूपेण अर्थः। पचति इत्यत्र पचधातोः विकृतिरूपं फलमर्थः। त्यजति इत्यत्र त्यजधातोः विभागः अर्थः। एवं रीत्या तत्तद्धातूनां तत्तत्फलविशेषवाचकत्वं। तदुत्तर आख्यातस्य तु अनुकूलव्यापारः अर्थः अथवा व्यापारमात्रमर्थः। फलस्य व्यापारे अनुकूलतासम्बन्धेन अन्वयः। अनुकूलव्यापारः अर्थः इति चेत् गौरवं भवति। शक्यतावच्छेदकम् अनुकूलव्यापारत्वं गुरु भवति। अतः लाघवात् व्यापारत्वं शक्यतावच्छेदकीकृत्य व्यापारः आख्यातस्य अर्थः। व्यापारस्य आख्यातार्थस्य धातुर्थस्य फलस्य च जन्यजनकभावः संसर्गमर्यादया भासते। समभिव्याहाररूप आकाङ्क्षया भासते। तदेव जन्यजनकभावः संसर्गमर्यादया लभ्यः। लडादि तिङाद्यर्थः वर्तमानत्व इष्टसाधनत्वादिकम् एकपदोत्तरत्व प्रत्यासत्या तत्रैव अन्वयति। आख्यातसामान्यस्य व्यापारो अर्थः। परन्तु लडादि तिङाद्यर्थस्तु लट् लृट् इत्यादि तिङाद्यर्थस्तु वर्तमानत्वादिकं। लटः वर्तमानत्वमर्थः लट्त्वेन रूपेण, लृटः भविष्यत्वमर्थः, लुङः भूतत्वमर्थः, एवं लिङः इष्टसाधनत्वमर्थः। आदिपदेन कृतिसाध्यत्वं बलवदनिष्ठ अनुबन्धित्वम् इत्यादिकं लडादि तिङाद्यर्थः। आख्यातसामान्यस्य तु अनुकूलव्यापारो अर्थः भवतु। लडादि तिङाद्यर्थः वर्तमानत्व इष्टसाधनत्वादिकं कुत्र अन्वेति इति चेत् व्यापारे एव अन्वेति। एकपदोत्तरत्व प्रत्यासत्या तत्रैव अन्वेति। अत्र आख्यातस्य व्यापारः अर्थः इत्युक्तं किल। तत्र आख्यातार्थे व्यापारे एव लडर्थस्य वर्तमानत्वस्य अन्वयः। एवं लिङ्गर्थस्य इष्टसाधनत्वस्य व्यापारे एव अन्वयः भवति। तत्र कारणं तु एकपदोत्तरत्व प्रत्यासत्या। अत्र एकपदं धातुपदं धातूत्तरप्रत्ययत्वम् इति। धातोत्तरप्रत्ययत्वम् इत्याकारकप्रत्यासक्तिः वर्तते। तदनुसारेण एकपदोत्तरत्वं धातोत्तरप्रत्ययत्वं यतः लडादि तिङः वर्तते, अतः तादृशपदान्तर्गत आख्यातार्थव्यापारे एव तेषाम् अन्वयः उचितः। भावप्रत्ययस्य घञ एवञ्च इदानीं किञ्चित् स्पष्टीक्रियते। जानाति इत्यादौ यथा धात्वर्थे अन्वयः स्वीक्रियते वर्तमानत्वादेः, तथा पचति इत्यादौ धात्वर्थे वर्तमानत्वाद अन्वयः न सम्भवति। कुत इत्युक्ते फल अनुत्पाददशायां व्यापारसत्त्वेपि पचति इति प्रयोगः स्यात्। पचति इति प्रयोगः वर्तते। चैत्रः विक्लित्यनुकूलं व्यापारं करोति। विक्लित्यरूपफलं तु नोत्पन्नं। तस्यां दशायां पचति इति प्रयोगः भवति। एतत् प्रयोगस्य उपपत्तिः कदा भवेत्? आख्यातार्थव्यापारे वर्तमानत्वान्वये एव भवेत्। यदि धात्वर्थः फलमिति उक्तं किल मण्डलमिश्रमते, अतः धात्वर्थे फले यदि वर्तमानत्वस्य अन्वयः स्यात् तदानीं फल अनुत्पाददशायां फलानुकूलव्यापारदशायां पचति इति प्रयोगः न स्यात्। कुतः? फलस्य वर्तमानत्वाभावात्। किञ्च पक्षिति इति प्रयोगः स्यात्। पक्षिति इति लृटः भविष्यत्वमर्थः। इदानीं फलं नोत्पन्नं, फलानुकूलव्यापारः वर्तते। अतः धात्वर्थफले यदि
लृडर्थस्य भविष्यत्वस्य अन्वयः स्यात् तदानीं फलस्य भविष्यत्वात् फलानुकूलव्यापारदशायां भक्ष्यते इति प्रयोगः स्यात्। किञ्च व्यापारः अतीतः फलं वर्तते, विक्लित्यनुकूलव्यापारः अतीतः विक्लित्यरूपफलं वर्तते, तदानीं पपाच इति प्रयोगः स्यात्। तत्र लिडर्थस्य अतीतत्वस्य यदि फले व्यापारे अन्वयः क्रियते तदानीं व्यापारस्य अतीतत्वात् फलसत्त्वकाले पपाच इति प्रयोगः अस्ति। इदानीं फलमस्ति, फलानुकूलव्यापारो नास्ति, अतीतः, तद्दशायां पपाच इति प्रयोगः वर्तते। यदि तावत् धात्वर्थे भूतत्वस्य अन्वयः स्यात् तर्हि फलस्य धात्वर्थस्य वर्तमानत्वात् भूतत्वं नास्ति इति अतीतत्वस्य बाधात् फलसत्त्वकाले व्यापार अतीतत्वदशायां पपाच इति प्रयोगः न स्यात्, फलस्य अतीतत्वाभावात्। एवं काशीं गच्छेत् इत्यत्र काशीसंयोगजनकक्रियायाः इष्टसाधनत्वं लभ्यते। तच्च यदि फले अन्वियात् तर्हि फलजनकक्रियायाः इष्टसाधनत्वं न लभ्येत। तस्मात् धात्वर्थफले लडादितिङाद्यर्थस्य नान्वयः, किन्तु आख्यातार्थव्यापारे एव लडादितिङाद्यर्थवर्तमानत्वादेः अन्वयः। तर्हि भावविहितगण्यादेः को अर्थः इति शङ्कायां भावप्रत्ययस्य घञादेः अनुकूलव्यापारे एव अर्थः। यथा पाकः इत्यत्र पचधातोत्तरं भावे घञ् प्रत्ययः, तत्र पचधातोः विक्लित्यरूपफलमर्थः मण्डनमते, घञ् प्रत्ययस्य अनुकूलव्यापारो अर्थः। तथा च पाकः इत्युक्ते विक्लित्यनुकूलो व्यापारः इति प्रतीयते। तेन व्यापारसत्त्वे फलानुत्पाददशायां पाको भविष्यति इति न प्रयोगः। इदानीं विक्लित्यनुकूलव्यापारः वर्तते, विक्लित्तिस्तु नोत्पन्ना, तद्दशायां पाको भविष्यति इति प्रयोगः स्यात्। यदि अनुकूलव्यापारः घञः अर्थो न भवेत् तदानीं विक्लितेः भविष्यत्वात् विक्लितरूपधात्वर्थे एव भविष्यत्वस्य अन्वयात् व्यापारसत्त्वे फलानुत्पाददशायां पाको भविष्यति इति प्रयोगः स्यात्। तद्वारणाय घञः अनुकूलव्यापारो अर्थः इति वक्तव्यम्। अनुकूलव्यापारे एव भविष्यत्वस्य अन्वयात् व्यापारसत्त्वकाले व्यापारस्य भविष्यत्वं न बाधितमिति पाको भविष्यति इति न प्रयोगः। न वा व्यापारविगमे फलसत्त्वे पाको विद्यते इति। व्यापारः अतीतः, विक्लितिरूपं फलं वर्तते, तद्दशायां पाको विद्यते इति प्रयोगः न भवति। कुतो न भवति इत्युक्ते यदि घञः व्यापारः अर्थः स्यात् तदानीं घञर्थव्यापारे विद्यते इति विद्युधात्वर्थः वर्तमानतायाः अन्वयः भवितुमर्हति। तथा सति व्यापारविगमे विक्लित्यनुकूलव्यापारस्य विद्यमानत्वं नास्ति इति पाको विद्यते इति प्रयोगः न भवति इति वक्तुं शक्यते। यदि घञः व्यापारो नार्थः तर्हि पचधात्वर्थफले एव विक्लित्यरूपफले एव विद्यते इति विद्यमानत्वस्य अन्वयो वक्तव्यः। फलस्य विद्यमानत्वमस्ति इति व्यापारविगमे फलसत्त्वे पाको विद्यते इति प्रयोगः भवेत्। तादृशप्रयोगवारणार्थं घञः अपि अनुकूलव्यापारः अर्थः, तत्रैव इतरपदार्थान्वयः इति वक्तव्यम्। किञ्च घञः यदि व्यापारार्थकत्वं नाङ्गीक्रियते तदा दोषान्तरमपि भवति। घटभूतलयोः मिथः संयोगः इति प्रयोगः वर्तते। अत्र घटभूतलयोः परस्परं संयोगः भवति इत्यर्थः। तद्वत् घटभूतलयोः मिथो गमनम् इति प्रयोगो नास्ति। यदि धातूत्तरस्य
घञादिप्रत्ययस्य व्यापारार्थकत्वं नाङ्गीक्रियते तर्हि गमनम् इति गमधातोः फलमेव किल अर्थः, संयोगरूपफलमर्थः। ल्यूट् प्रत्ययस्य तु अर्थो नास्ति। तथा अस्ति घटभूतलयोः मिथोगमनमित्यस्य घटभूतलयोः मिथसंयोगः इत्येव अर्थः भवेत्। मिथसंयोगस्य अबाधितत्वात् मिथसंयोगः इतिवत् मिथो गमनम् इत्यपि प्रयोगः भवेत्। तादृशप्रयोगवारणार्थं ल्युट् प्रत्ययस्य अनुकूलव्यापारः अर्थः इति यदि अङ्गीक्रियते तर्हि घटभूतलयोः संयोगसत्त्वेपि संयोगानुकूलव्यापारो नास्ति इति कृत्वा मिथोगमनम् इति प्रयोगः न भवति इति वक्तुं शक्यते। भवतु तत्र एतेषां मते धातोः संयोगविभागादिरूपं फलमर्थः आख्यातस्य प्रयत्नः अर्थः इति उक्तम्, अथवा व्यापारः अर्थः इत्युक्तं। प्रयत्नः नार्थं व्यापारः अर्थः। एवं सति धात्वर्थतावच्छेदक फलशालित्वं कर्मत्वम् इति कर्मत्वं वक्तव्यं किल। इदानीं फलस्य धात्वर्थत्वे धात्वर्थतावच्छेदकत्वं फलस्य नास्ति इति धात्वर्थतावच्छेदकफलशालित्वरूपं कर्मत्वं कथं मण्डनमिश्रमते भवेत् इति शङ्कायां धातोः व्यापारमात्रमर्थः इति धातोः फलमात्रमर्थः इति वदतः मण्डनमिश्रस्य कर्मत्वम् अन्यादृशं। कीदृशं? प्रत्ययोपनीत परसमवेतव्यापारजन्य धात्वर्थफलशालित्वं। धातोः फलमेव अर्थः, धातोत्तरप्रत्ययस्य व्यापारो अर्थः, स च व्यापारः परसमवेतो व्यापारः। एवञ्च प्रत्ययेन उपस्थापितः यः परसमवेतव्यापारः तज्जन्यं यत् धात्वर्थभूतं फलं तादृशफलाश्रयत्वमेव कर्मत्वं मण्डनमिश्राणां मते। अत्र प्रत्ययपदेन तत्तद्धातुसमभिव्याहृतप्रत्ययः ग्राह्यः। तत्तद्धातुसमभिव्याहृतप्रत्ययोपनीत परसमवेतव्यापारजन्य धात्वर्थफलाश्रयत्वं कर्मत्वं तत्तद्धातुकर्मत्वम् इति पर्यवसितं भवतु। इदानीं चैत्रः तण्डुलं पचति इत्यत्र पचधातोः विक्लितिः अर्थः इति आसीत्। आख्यातस्य व्यापारो अर्थः। तण्डुलपदोत्तर द्वितीयायाः धात्वर्थफलान्वयी आधेयत्वमर्थः। तथा च तण्डुलं पचति इत्यत्र तण्डुलपदोत्तर द्वितीयायाः आधेयत्वमर्थः। तच्च आधेयत्वं तण्डुलनिष्ठं फलं फले अन्वेति, धात्वर्थफले अन्वेति। चैत्रः तण्डुलं पचति इत्यत्र मण्डनमते पचधातोः विक्लितिरर्थः। विक्लितिरूपफलान्वयी आधेयत्वं तण्डुलपदोत्तर द्वितीयायाः अर्थः। तण्डुलनिष्ठा या विक्लितिः, विक्लितेः जनकतासम्बन्धेन आख्यातार्थे व्यापारे अन्वयः। तथा च तण्डुलनिष्ठ विक्लितिजनकव्यापारः इति बोधो जायते। चैत्रेण पच्यते तण्डुलः इत्यत्र तृतीया विभक्त्या व्यापारः अभिधीयते। तृतीया विभक्त्या तत्रापि आधेयत्वमेव अभिधीयते, परन्तु तादृशम् आधेयत्वं न धात्वर्थे फले अन्वेति, किन्तु व्यापारे अन्वेति। एवञ्च व्यापारनिष्ठञ्च तृतीयादिना अभिधीयते। एवञ्च तण्डुलं पचति चैत्रः इत्यस्य तण्डुलवृत्तिफलविशेषजनकव्यापारवांश्चैत्रः इत्याकारक बोधः भवति। तण्डुलपदोत्तर द्वितीयायाः आधेयत्वमर्थः, तस्य पचिधात्वर्थफले विक्लितो अन्वयः, फलस्य च जनकतासम्बन्धेन आख्यातार्थे व्यापारे अन्वयः,
आख्यातार्थव्यापारस्य चैत्रे अन्वयः इति तण्डुलवृत्ति विकृतिरूपफलजनकव्यापारमांश्चैत्रः इति बोधः। मैत्रेण पच्यते तण्डुलः इत्यत्र मैत्रेण इति तृतीयायाः आधेयत्वमर्थः। तस्य च आधेयत्वस्य व्यापारे अन्वयः। मैत्रनिष्ठः यः व्यापारः आख्यातार्थव्यापारे अन्वयः। तादृशव्यापारस्य जन्यतासम्बन्धेन धात्वर्थे फले अन्वयः। धात्वर्थफलस्य आश्रयितासम्बन्धेन तण्डुले अन्वयः। एवञ्च मैत्रनिष्ठ व्यापारजन्य फलविशेषशाली तण्डुलः इति बोधः। फलव्यापारयोः विशेषणविशेष्यभावभेदादेव कर्तृकर्मप्रत्ययव्यवहारः। एवञ्च तदुपरि यदि आख्यातस्य कर्माख्यातस्य कर्त्राख्यातस्य उभयस्यापि व्यापारः अर्थः तत्र कर्त्राख्यातस्थले द्वितीयार्थस्य आधेयत्वस्य फले अन्वयः, कर्माख्यातस्थले तृतीयार्थस्य आधेयत्वस्य व्यापारे अन्वयः इति पूर्वमुक्तं भवता। तत्र काचन शङ्का भवति। उभयोरपि आख्यातयोः कर्त्राख्यातकर्माख्यातयोः व्यापारबोधकत्वे सति अयं कर्तृप्रत्ययः अयं कर्मप्रत्ययः इति व्यवहारः कथम्? उभयोः व्यापारबोधकत्व अविशेषात् इत्याशङ्कायामाह। फलव्यापारयोः विशेषणविशेष्यभावभेदादेव कर्तृकर्मप्रत्ययव्यवहारः इति। कर्त्राख्यातस्थले फलं तावत् आख्यातार्थे व्यापारे जनकतासम्बन्धेन विशेषणं। कर्माख्यातस्थले फलम् आख्यातार्थव्यापारस्य जन्यतासम्बन्धेन विशेष्यं भवति। एवञ्च कर्त्राख्यातस्थले फलं विशेषणं व्यापारो विशेष्यः। तण्डुलनिष्ठविकृत्यनुकूलव्यापारः इति बोधात्। कर्माख्यातस्थले तु व्यापारः विशेषणं फलं विशेष्यं। तण्डुलनिष्ठव्यापारजन्यफलमिति बोधात्। एवञ्च फलव्यापारयोः धात्वर्थ आख्यातार्थयोः विशेषणविशेष्यभावभेदादेव कर्तृकर्मप्रत्ययव्यवहारः। तथा च फलविशेषणक स्वार्थव्यापारविशेष्यक बोधजनकप्रत्ययत्वं कर्तृप्रत्ययत्वं। स्वार्थव्यापारविशेषणक फलविशेष्यक बोधजनकत्वं कर्मप्रत्ययत्वम् इति फलितोऽर्थः। फलविशेषणक स्वार्थव्यापारविशेष्यक बोधजनकप्रत्ययत्वं कर्तृप्रत्ययत्वं। स्वार्थव्यापारविशेषणक फलविशेष्यक बोधजनकत्वं कर्मप्रत्ययत्वम् इति भेदः। वस्तुतस्तु आख्यातस्यैव तृतीयाया अपि व्यापारे एव अर्थः। इदानीं तु कर्माख्यातस्थलेपि तृतीयायाः आधेयत्वमर्थः आख्यातस्य व्यापारोऽर्थः तदन्वये तृतीयार्थ आधेयत्वमिति पूर्वमुक्तम्। इदानीं वस्तुतस्तु इति इत्यादिना किं वदति, यदि आख्यातस्य व्यापारार्थकत्वं स्वीक्रियते, तृतीयायाः आधेयत्वमर्थः इति स्वीक्रियते, तर्हि चैत्रेण पच्यते तण्डुलः इत्यत्र यद्यपि निर्वाहो भवति, परन्तु चैत्रेण पक्वस्तण्डुलः इत्यत्र आख्यातस्य विरहात् अस्मिन् वाक्ये चैत्रेण इति तृतीयार्थ आधेयत्वस्य व्यापारे अन्वयः वक्तुं न शक्यते व्यापारवाचकस्य आख्यातस्य अभावात्। अतः तत्र किं कर्तव्यं? चैत्रेण पक्वः तण्डुलः इत्यत्र तृतीयायाः व्यापारः अर्थः इति स्वीकृत्य व्यापारे चैत्रस्य आधेयतासम्बन्धेन अन्वयः, तृतीयार्थव्यापारस्य च जन्यतासम्बन्धेन धात्वर्थफले अन्वयः, विक्लुतो अन्वयः। तदनन्तरं तप्रत्ययस्य तु आश्रयो अर्थः
तस्य तण्डुले अन्वयः। एवञ्च चैत्रवृत्तिव्यापारजन्य विकृत्याश्रयः तण्डुलः इति बोधः भवति। एवञ्च आख्यातविरहस्थले चैत्रेण पक्वस्तण्डुल इत्यादौ तृतीयायाः व्यापारार्थकत्वम् अवश्यं स्वीकरणीयं भवति इति कृत्वा तत्र तृतीयायाः व्यापारार्थकत्वं चैत्रेण पच्यते तण्डुलः इत्यत्र तृतीयायाः आधेयत्वार्थकत्वमिति स्वीकारे व्युत्पत्तिवैचित्र्यं भवेत्। अतः उभयसाधारण्यानुसारेण तृतीयायाः व्यापारे एव अर्थः। चैत्रेण पच्यते तण्डुल इत्यत्रापि तृतीयायाः व्यापारे एव अर्थः। कर्माख्यातस्य च पच्यते इति आख्यातस्य च धात्वर्थफलनिरूपितम् अधिकरणत्वम् अर्थः। तथा च चैत्रेण पच्यते तण्डुलः इत्येतत् तृतीयायाः व्यापारो अर्थः। तत्र चैत्रस्य आधेयतासम्बन्धेन अन्वयः, व्यापारस्य च जन्यतासम्बन्धेन धात्वर्थफले विक्लुतो अन्वयः। आख्यातस्य तु अधिकरणत्वम् अर्थः। अत्र अधिकरणत्वे निरूपितत्वसम्बन्धेन धात्वर्थफलस्य अन्वयः। अधिकरणत्वस्य पुनः आश्रयतासम्बन्धेन तण्डुले अन्वयः। चैत्रवृत्ति व्यापारजन्य विक्लृतिनिरूपित अधिकरणत्वाश्रयः तण्डुलः इति बोधो भवति। कर्मकृतः आश्रयः अर्थः। कर्मकृत नाम पक्वः तण्डुलः इत्यत्र कर्मण्यर्थे कृत्प्रत्ययो भवति, तत्र आश्रयः अर्थः। तथा च विकृत्याश्रयः तण्डुलः इति बोधः। धातोः विक्लितिरर्थः तप्रत्ययस्य आश्रयोऽर्थः। विकृत्याश्रयः तण्डुलः इति बोधः। कर्तृकृतश्च पक्ता, चैत्रः पक्ता इत्यत्र कर्तृर्थकतृच् प्रत्ययस्य व्यापाराश्रयः अर्थः। एवञ्च चैत्रः व्यापाराश्रयः इति बोधो जायते। कुतः अत्र आश्रयार्थकत्वं स्वीकृतं? कर्मकृतः कर्तृकृतश्च आश्रयार्थकत्वं किमर्थं स्वीकृतमिति चेत् सामानाधिकरण्यानुरोधात्। कर्मवाचकपदेन साकं कर्तृवाचकपदेन साकम् एतादृशकृत्प्रत्ययस्य सामानाधिकरण्यम् अस्ति। पक्वः तण्डुलः, चैत्रः पक्ता इति सामानाधिकरण्यस्य च एकार्थबोधकत्वनियमात् आश्रयार्थकत्वस्वीकारे एव आश्रयाभिन्नः विक्लित्याश्रयाभिन्नः तण्डुलः, एवं व्यापाराश्रयाभिन्नः चैत्रः इति बोधः भवितुमर्हति। अतः सामानाधिकरण्यानुरोधात् अत्र आश्रयो अर्थः, न तु आश्रय व्यापारः अर्थः। तदेव कर्तृकर्म सामानाधिकरण्यानुरोधात् जानाति इत्यादि प्रयोगे तु पूर्वोक्तैव रीतिः अनुसर्तव्या। तत्र धातोः फलमर्थः आख्यातस्य व्यापारः अर्थः इत्युक्ते जानाति इत्यादि स्थले सविषयिक धातुस्थले तत्र व्यापारार्थकत्वं नैव भवितुमर्हति ज्ञानानुकूलव्यापारस्य अभावात्। तादृशस्थले किं कर्तव्यम् इति चेत् तत्र धातोः ज्ञानम् अर्थः, आख्यातस्य तु आश्रयत्वम् अर्थः। ज्ञानाश्रयश्चैत्रः, ज्ञायते घटः इत्यत्र तु विषयत्वम् अर्थः, ज्ञानविषयो घटः इति बोधो भवति इति पूर्वोक्तैव रीतिः अनुसर्तव्या जानाति इत्यादौ।